अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। जम्मू-कश्मीरे तृतीयान्तिमचरणाय प्रचारः सजवं प्रवर्तमानः। प्रधानमन्त्री नरेन्द्र मोदी जम्मू संभागे तावत् कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड़गे इत्येषः जसरोता रामनगरयोः जनसभाः सम्बोधयेताम्। युगपदेव प्रियंका गान्धी बिलावर बिश्नाह इति स्थलद्वये जनसभोद्बोधन कार्यक्रमः नियतः। हरियाणा निर्वाचनम् आलक्ष्य सकलदलैः सजवं प्रचारः समाचर्यते। प्रधानमन्त्री नरेन्द्र मोदी हिसारस्थले तावत् कांग्रेस आप जेजेपी इल्लोद इति दलानां नेतारः जनसभाः सम्बोधयेयुः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य तेलंगाना राज्ये स्थिते नालसर विश्वविद्यालयस्य 21तमे दीक्षान्तसमारोहे उपस्थिता स्यात्। सिकंदराबाद स्थले भारतीय कला महोत्सवमपि उद्घाटयेत् राष्ट्रपतिः। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य संयुक्त राष्ट्र महासभायाः 79तमं सत्रं सम्बोधयेत्। वैश्विकप्रकरणेषु भारतस्य पक्षम् उपस्थापयेत् असौ। पाकिस्तान प्रधानमन्त्रिणः आरोपान् अपि प्रत्युत्तरिष्यति विदेशमन्त्री। लेबनान देशस्य बेरूत स्थले इस्राएल पक्षतः वायवीयाक्रमणम्। आक्रमणे 6 जनाः मृताः, 91 जनाः व्रणिताः जाताः। हिजबुल्लाह प्रमुखः नसरल्ला इत्येषः सुरक्षितः अस्ति। संयुक्त राष्ट्र महासचिवः अस्थायी संघर्ष विराम प्रस्तावस्य कृतवान् समर्थनम्। क्रीडावार्तायां कानपुर निकष स्पर्धायाः द्वितीय दिवसे अद्य बांग्लादेश दलं त्रिस्तोभहानिपुरस्सरं 7,100 धावनाङ्कात् अधुना अग्रे क्रीड्येत। ह्यः वृष्टिकारणात् केवलं 35 कन्दुकक्षेपचक्रे एव क्रीडिता आसीत् स्पर्धा। वार्ताः विस्तरेण। जम्मू-कश्मीरे विधानसभा निर्वाचनस्य तृतीयान्तिमचरणाय प्रचारः सर्वात्मना जायमानः अस्ति। तावत् प्रधानमन्त्री नरेन्द्र मोदी अद्य जम्मू-कश्मीर हरियाणा विधानसभा निर्वाचनम् अवलम्ब्य प्रचाराभियाने सम्मिलितः स्यात्। भाजपेति दलस्य समर्थने मोदिनः प्रथमा जनसभा मध्याह्ने 12 वादने जम्मू संभागे आयोजिता स्यात्। ध्येयं यत् अक्टोबर मासस्य प्रथमे दिनाङ्के तत्र प्रदेशे तृतीयान्तिमचरणात्मकं मतदानं भविष्यति। तावत् जम्मू संभागे जनसभायोजनानन्तरं प्रधानमन्त्री नरेन्द्र मोदी हरियाणा राज्यस्य हिसार स्थले जनसभां सम्बोधयेत्। अवधेयं यत् हिसार स्थले भाजपेति दलपक्षतः डॉक्टर कमल गुप्ता इत्येषः निर्वाचनं स्पर्धते। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य तेलंगाना यात्रायै गच्छेत्। अत्रान्तरे राष्ट्रपतिः हैदराबादे नल्सर यूनिवर्सिटी ऑफ लॉ इत्येतस्य विश्वविद्यालयस्य 21तमे दीक्षान्तसमारोहे सहभागितां समाचरेत्। निजयात्रावधौ राष्ट्रपतिवर्या सिकंदराबाद नगरे स्थिते निलयम् इत्यत्र ऐषमः भारतीय कला महोत्सवमपि उद्घाटयेत्। 8 दिनात्मके एतस्मिन् कला महोत्सवे अरुणाचल प्रदेश, असम, मणिपुर, मेघालय, मिजोरम, नागालैंड, सिक्किम, त्रिपुरा राज्यानां कला संस्कृति शिल्पादीनां वैविध्यं प्रदर्शितं स्यात्। हरियाणा राज्यस्य रेवाड़ी क्षेत्रे भाजपा दलस्य वरिष्ठः नेता अमित शाहः गतदिने जनसभां सम्बोधितवान्। अमित शाहः सेनायाः अपमानाय अथ अग्निवीर विषये भ्रमोत्पादनाय कांग्रेस दलम् आक्षिप्तवान्। सहैव एमएसपी इति न्यूनतम समर्थन मूल्य विषये कांग्रेस दलम् आक्षिपन् उक्तवान् यत् कांग्रेस दलं केवलं जनमतं प्राप्तुं न्यूनतम समर्थन मूल्य विषये कृषकान् असत्य भाषणेन भ्रामयति। कांग्रेस पार्टी राहुल बाबा को अभी किसी एनजीओ ने पकड़ा दिया है कि एमएसपी बोलने से वोट मिल जाएंगे। राहुल बाबा, एमएसपी का फुल फॉर्म मालूम है क्या आपको? एमएसपी किसको कहते हैं मालूम है क्या? खरीफ का क्रॉप कौन सा है, रबी का कौन सा है,
कुछ मालूम है क्या? पूरे देश भर में कांग्रेस की सरकारें जो चल रही है वो एमएसपी के नाम पर किसानों के सामने झूठ बोलने का बंद करिए। भारतीय जनता पार्टी हरियाणा की सरकार मिनिमम सपोर्ट प्राइस पर 24 क्रॉप खरीद रही है, 24 के 24 क्रॉप खरीद। भाजपेति दलस्य अध्यक्षः केन्द्रीयमन्त्री च जेपी नड्डाः जम्मूकश्मीरक्षेत्रे द्वयोः चरणयोः विधानसभानिर्वाचनानि शान्तिपूर्वकं समापनस्य श्रेयः मोदीप्रशासनस्य नीतिभ्यः दत्तवान्। मतदानस्य चरणद्वयात् स्पष्टं भवति यत् जम्मूकश्मीरक्षेत्रस्य जनाः शान्तिं, स्थिरतां, विकासं च इच्छन्ति इत्यपि उक्तवान् जेपी नड्डाः। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः गतदिने जम्मूकश्मीरे जनसभां सम्बोधितवान्। कांग्रेस एनसी पीडीपी दलानि आक्षिपन् योगी आदित्यनाथः अवदत् यत् एतैः दलैः परिवारवादस्य प्रवर्धनं विधाय आतङ्कवादोत्पादनं कृतम् अस्ति। हरियाणाराज्ये कांग्रेस दलस्य अन्तर्कोलाहलम् अधुना समक्षम् अस्ति। दलेन अनुशासनात्मकं कार्याचरणम् आरब्धम्। कांग्रेस दलेन 6 वर्षाणि यावत् 13 नेतारः दलात् निष्कासिताः सन्ति। हरियाणा प्रदेशस्य कांग्रेस दलेन उक्तं यत् एते नेतारः प्रत्याशिनां विरुद्धं विधानसभा निर्वाचने दलविरोधि गतिविधिषु प्रवृत्ताः दृष्टिङ्गताः आसन्। अधुना प्रधानमन्त्री जनारोग्य योजनायाम् आयुषपुटकं समावेशितं भविष्यति। केन्द्रीय आयुषमन्त्री प्रतापराव जाधवः मोदी प्रशासनस्य 100 दिवसानाम् उपलब्धयः पत्रकारान् बोधयन् उक्तवान् यत् प्रधानमन्त्रिणः नेतृत्वे आयुर्वेदस्य मान्यता सम्पूर्णे अपि विश्वे व्यापृता अस्ति। अथ च भविष्ये आयुर्वेदस्य प्रचारार्थं प्रशासनं प्रतिबद्धमपि अस्ति। सः उक्तवान् यत् अद्यावधि प्रशासनस्य आयोजितानि सन्ति। एतदतिरिक्तम् अधुना प्रशासनं प्रत्येकस्मिन् गृहे आयुर्वेदः गच्छेत्। एतदर्थं प्रतिगृहम् आयुर्वेद कार्यक्रमस्य आरम्भं करिष्यति। संस्कृतभाषायाः प्रचारप्रसारम् उद्दिश्य न केवलं भारते प्रत्युत सम्पूर्णे अपि विश्वे समये समये विभिन्नाः प्रकल्पाः समाचर्यन्ते। एतस्मिन् हि क्रमे मॉरिशस देशस्य ला लौरा स्थले सद्यः पूर्वमेव संस्कृतमहोत्सवः समायोजितं गतः। एतस्मिन् कार्यक्रमे प्रधानमन्त्री प्रवीणकुमार जगन्नाथः मुख्यातिथिरूपेण उपस्थितः अभवत्। अथ संस्कृतं पठद्भ्यः छात्रेभ्यः प्रमाणपत्राणि दत्तवान्। मॉरिशस देशस्य लालौरा स्थले विशेषतः बालेषु संस्कृतस्य प्रचारार्थं सुलभ संस्कृत क्लास इत्याख्यायाः संस्थायाः संस्कृतमहोत्सवाख्यः वार्षिककार्यक्रमः सद्यः पूर्वमेव समायोजितं गतः। एतस्मिन् कार्यक्रमे मॉरिशस देशस्य प्रधानमन्त्री प्रवीणकुमार जगन्नाथः मुख्यातिथित्वेन उपस्थितः अभवत्। कार्यक्रमं सम्बोधयन् प्रधानमन्त्री प्रवीणकुमार जगन्नाथः तत्र संस्कृतप्रचारे संलग्नाय आचार्य पूरण तिवारी इत्येतस्मै निःशुल्कं यानं प्रापयिष्यति इति उक्तवान्, येन तत्र मॉरिशस देशे भूयोऽपि संस्कृतस्य प्रचाराय सहायता भवेत्। संस्कृतभाषा सर्वपुरातनभाषा अस्ति। अनेके जनाः संस्कृतं पठन्ति, यतोहि अस्माकं ग्रन्थाः संस्कृते रचिताः सन्ति। वेदाः, उपनिषदः, महाभारतं, रामायणम् इत्यादयः सर्वे एव ग्रन्थाः संस्कृते निबद्धाः सन्ति। कार्यक्रमे उपस्थितं जनसमूहं सम्बोधयन् प्रवीणकुमार जगन्नाथः कथितवान् यत् वसुधैव कुटुम्बकम् इति भावनायाः संकल्पना संस्कृतज्ञानं विना नैव सम्भवा। संस्कृतेन वयम् अन्याः भाषाः अपि अवगन्तुं शक्नुमः, येन कारणेन विद्वांसः संस्कृतभाषां पूर्णभाषात्वेन स्वीकृतवन्तः सन्ति। मॉरिशस देशे अनेकेषां संस्कृतगर्भितशब्दानां प्रयोगः भवति, यथा सभा, सत्संग, मण्डली, जागृति, यद्धि अस्मान् सदैव जागरूकतां शिक्षयति। भारतं चिन्तयति यत् सर्वैः एव परिवारत्वेन व्यवहर्तव्यम्, अथ एतत् संस्कृतम् एव शिक्षयति।
मॉरिशस देशस्य प्रधानमन्त्री प्रवीणकुमार जगन्नाथः इतोपि कथितवान् यत् न केवलं लालौरा स्थले प्रत्युत सम्पूर्णे अपि मॉरिशस देशे संस्कृतस्य प्रचारः भवेत् तदर्थं प्रशासनं प्रयत्नं करोति। प्रशासनं धर्म संस्कृत भाषादीनां समेधनम् उद्दिश्य प्रतिबद्धमस्ति। MGI इति महात्मा गान्धी संस्थानं 18तः 12 वर्षायुवर्गेभ्यः छात्रेभ्यः संस्कृत पाठ्यक्रमान् सञ्चालयति। संस्कृतभाषायां माध्यमिकस्तरे शिक्षणव्यवस्था प्रकल्पिता अस्ति। तत्रैव संस्कृतभाषायां PhD इति विद्यावारिधि उपाध्यर्थमपि अत्र मॉरिशस देशे शिक्षा प्रदीयते। अहं कामये यत् आचार्य पूर्ण तिवारी इत्येषः न हि केवलं लालोरास्थले एव प्रत्युत सम्पूर्णे अपि मॉरिशस देशे संस्कृतस्य प्रचारं कुर्यात्। अत्र कार्यक्रमे मॉरिशस देशस्य शिक्षामन्त्रिपदासीना लीलादेवी दुक्कन् इत्येषा उक्तवती यत् नैव तद्दिनं दूरं यदा मॉरिशस देशे प्राथमिकविद्यालयेषु संस्कृतस्य अध्ययनं समारब्धं भविष्यति। तावत् कार्यक्रमे उपस्थितः कला संस्कृतिमन्त्री अविनाशतिलकः छात्रेभ्यः प्रमाणपत्रं प्रदत्तवान्। मॉरिशस देशे भारतस्य उच्चायुक्तपदासीना के नन्दिनी सिंघला इत्येषा उक्तवती यत् एतादृशानां संस्कृतकार्यक्रमाणाम् आयोजनेन द्वयोः देशयोः मध्ये सम्बन्धाः सुदृढाः भवन्ति। संस्कृत गई तो संस्कृति गई इत्याख्यम् उद्घोषमपि तया प्रकाशितम्। सुलभ संस्कृत क्लास इति संस्थायाः संयोजिका सविता तिवारी उक्तवती यत् वयं संस्कृतभाषायाः ज्ञानेन सममेव संस्कारशिक्षणमपि वर्धामहे, येन बालानां चरित्रनिर्माणे सहायता भवेत्। इस्रायेल देशेन लेबनान देशस्य बेरूत् इत्यत्र वायवीयाक्रमणं विहितं, यस्मिन् 6 जनाः मृताः। एतस्मिन् आक्रमणे 91 जनाः व्रणिताः अपि जाताः सन्ति। हिज्बुल्लाह संघटनेन स्वीयप्रमुखः हसन नसरुल्लाह इत्येषः सुरक्षितः अस्ति इति उद्घुष्टम्। पूर्वम् इस्रायेल देशेन एतस्मिन् आक्रमणे नसरुल्लाह इत्येषः मृतः इति उक्तमासीत्। इदानीं संयुक्तराष्ट्रमहासचिवः अस्थायियुद्धविरामप्रस्तावस्य समर्थनं कृतवान्। आक्रमणविषये इस्रायेल देशः कथयति यत् अस्माभिः बेरूत् नगरस्य हिज्बुल्लाह इत्यस्य स्थलेषु रणनीतिकरूपेण आक्रमणं क्रियमाणमस्ति, येषु शास्त्रनिर्माणस्थलानि, भण्डारणं, प्रमुखकेन्द्राणि च सन्ति। वीक्षकाः, वार्तावल्याः समीक्षकाः च अत्र भवतः सर्वान् संस्कृतानुरागिजनान् वयं सविनयं स्मारयामः यत् वार्तावल्याः नवाङ्कम् अद्य पूर्वतः विनिर्धारिते काले अर्थात् सायं 6:30 भवन्तः द्रष्टुं शक्नुवन्ति। एतस्य च पुनः प्रसारणं रविवासरे प्रातः 7:30 भविष्यति इति अवधेयम्। भाषी जगत् सुहृत् नागानां मणियो यथा तद्वद् वेदाङ्गशास्त्राणां गणितं मूर्धनि संस्थितम्। एवं देव चतुर्दशात्मक जगत् रूपेण जात पुनः। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।